ॐ शुक्लाम्भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानां एकदन्तमुपास्महे। ॐ गणानां त्वा गणपतिं भवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिस्सीदसाधनम्। ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्रयवतु। श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते रुद्राय। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। अधात पञ्चाङ्गरुद्राणान्यासपूर्वकं जपहोमार्चनाभिषेकविधिं या आख्यास्यामः। हरिः ॐ। ओङ्कारमन्तसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मै ओङ्काराय नमो नमः। नमस्ते देवदेवेश नमस्ते परमेश्वर नमस्ते वृषभारूढनकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ नमस्ते रुद्रमन्यव उतो तैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः। या तैषः शिवतमा शिवं बभूवते धनुः शिवाशरव्या या तवतया नो रुद्रमुडया। ॐ नमो भगवते रुद्राय। नम ॐ पूर्वाङ्गरुद्राय नमः। महादेवं महात्मानं महापातकनाशनं महापापहरं वन्दे मकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ मं निधनपतये नमः। निधनपदान्तिकाय नमः। ऊर्ध्वाय नमः। ऊर्ध्वलिङ्गाय नमः। हिरण्याय नमः। हिरण्यलिङ्गाय नमः। सुवर्णाय नमः। सुवर्णलिङ्गाय नमः। दिव्याय नमः। दिव्यलिङ्गाय नमः। सर्वाय नमः। सर्वलिङ्गाय नमः। भवाय नमः। भवलिङ्गाय नमः। सर्वाय नमः। सर्वलिङ्गाय नमः। शिवाय नमः। शिवलिङ्गाय नमः। ज्वलाय नमः। ज्वरलिङ्गाय नमः। आत्माय नमः। आत्मलिङ्गाय नमः। परमाय नमः। परमलिङ्गाय नमः। एतत्सोमस्य सूर्यस्य सर्वलिङ्गग्स्थापयति पाणिमन्त्रं पवित्रम्। ॐ नमो भगवते रुद्राय। मम ॐ दक्षिणाङ्गरुद्राय नमः। शिवं शान्तं जगन्नाथं लोकानुग्रहकारणं शिवमेकं परं वन्दे शिकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ शिं अपैतु मृत्युरमृतन्न आगन् वैवस्वतो नो अभयं कृणोतु। भरणं वनस्पतेरिवाविनश्यतागुं रयिः सचतान्नस्य श्रीपतिः। ॐ नमो भगवते रुद्राय। शिं ॐ पश्चिमाङ्गरुद्राय नमः। वाहनं वृषभो यस्य वासुकी कण्ठभूषणं वामे शक्तिधरं वन्दे वकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ वां प्राणानां घ्रन्दिरचिरुद्रो मा विशान्तकः तेनान्नेन आप्यायस्व। नमो रुद्राय विष्णवे मृत्युर्मे पाहि। ॐ नमो भगवते रुद्राय। वां ॐ उत्तराङ्गरुद्राय नमः। यत्र कुत्र स्थितं देवं सर्वव्यापिनमीश्वरं यल्लिङ्गं पूजये नित्यं यकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ यं यो रुद्रो अग्नौ यो अप्सु यो ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु। ॐ नमो भगवते रुद्राय। यं ॐ ऊर्ध्वाङ्गरुद्राय नमः। ॐ भूर्भुवस्सुवः ॐ
तत्पुरुषा विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् संवर्ताग्नितरिप्रदीप्तकनकप्रस्पद्यतेजोमयं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अद्देन्दुद्दितलोलपिङ्गलजटाभारप्रबद्धोरगं वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः ॐ नमो भगवते रुद्राय ॐ पूर्वमुखाय नमः ॐ भूर्भुवस्सुवः ॐ मम अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः कालाभ्रभ्रपराञ्जनद्युतिनिवं यावृत्तपिङ्गेक्षणं कर्णोद्भासितभोगिमस्तकमनप्रोद्घीर्णदंशाङ्कुरं सर्पप्रोतकपालसुक्तिसकलौ याकीर्णसच्चेकरं वन्दे दक्षिणमीश्वरस्य कुटिलभ्रूभङ्गरौद्रं मुखम् ॐ नमो भगवते रुद्राय ॐ दक्षिणमुखाय नमः ॐ भूर्भुवस्सुवः ॐ सिं सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्वमां भवोद्भवाय नमः परालेयाचलमिन्दुकुन्दधवलं गोक्षीरफेन प्रभं भस्माभ्यक्तमनङ्गदेहदहनज्वालावलीलोचनं ब्रह्मेन्द्राधिमरुद्गणैः स्तुतिपदैरभ्यर्चितं योगिभिः वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमम् ॐ नमो भगवते रुद्राय ॐ पश्चिममुखाय नमः ॐ भूर्भुवस्सुवः ॐ वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुगण्डस्थलं भ्रूविक्षेपकटाक्षवीक्षणसंसक्तकरुणोत्पलं स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे पूर्णशशाङ्कमण्डलनिभं वक्त्रं हरस्योत्तरम् ॐ नमो भगवते रुद्राय वां उत्तरमुखाय नमः ॐ भूर्भुवस्सुवः ॐ यं ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो व्यक्ताव्यक्तगुणेतरं परतरं व्यक्ताव्यक्तगुणेतरं परतरं सत्यं तत्त्वात्मकं तस्मादुत्तमतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओङ्कारादिसमस्त्रमन्त्रजनकं सूक्ष्मादिसूक्ष्मं परं शान्तं पञ्चममीश्वरस्य वदनं कव्यापि तेजोमयम् ॐ नमो भगवते रुद्राय यं ऊर्ध्वमुखाय नमः पूर्वे पशुपतिपासु दक्षिणे पातु शङ्करः पश्चिमे पातु विश्वेशो नीलकण्ठस्तदोत्तरे ऐशान्यां पातु मां शर्वो ह्याग्नेय्यां पार्वतीपतिः नैऋत्यां पातु मां रुद्रो वायव्यां नीललोहितः ऊर्ध्वेति लोचनः पातु अधरायां महेश्वरः एताभ्यो दशदिग्भ्यस्तु सर्वतः पातु शङ्करः नारुद्रो रुद्धमर्चये हेतु न्यासपूर्वकं जपहोमार्चनाभिषेकविधिं या आख्यास्यामः या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवासन्तमया गिरिशन्ताभिशाकसीः शिखायै नमः अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि तेषागुं सहस्रयोजने वदन्वानि तन्मसि शिरसे नमः सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषागुं सहस्रयोजने वदन्वानि तन्मसि ललाटाय नमः अगुंसस्सुषिषद्वशुरन्तरिक्षसद्धोता वेदिशदतिधिर्दुरो न सतो नृषद्वरसदृतसब्जो मसदब्जागोजारुतजा अद्रिजारुतं बृहतु भ्रुवोर्मध्याय नमः त्र्यम्बकय्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतातु नेत्राभ्या नमः नमस्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सोऽध्याय च सरस्याय च नमो नाध्याय च वैशन्ताय च कर्णाभ्या नमः मानस्तोके तनये मान आयुषिमानो गोषुमानो अश्वेषु रीरिषः
वीरान्मानो रुद्रभामितो वदीर्हविष्मन्तो नमसा विधेमते नासिकाभ्यां नमः अवतत्यतनुस्त्वगुं सहस्राक्षशतेषुधे निशीर्यशिल्याणां मुखाशिवो नः सुमना भव मुखाय नमः नीलग्रीवास्थितिकण्ठाः सर्वा अधः क्षमाचराः तेषागुं सहस्रयोजने वदन्वानि तन्मसि कण्ठाय नमः नीलग्रीवासितिकण्ठा दिवगुं रुद्रा उपसृताः तेषागुं सहस्रयोजने वदन्वानि तन्मसि उपकण्ठाय नमः नमस्ते अस्त्वायुधाय नातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने बाहुभ्यां नमः या ते हेतिर्मीडुष्टमहस्ते बभूवते दनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा उपबाहुभ्यां नमः परिनो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य धुर्मतिरघायोः अवस्थिरामगवद्यस्तनुष्वमीड्वस्तोकाय तनयाय मणिबन्धाभ्यां नमः ये तीर्थानि प्रचरन्तु शुकावन्तो निषङ्गिनः तेषागुं सहस्रयोजने वदन्वानि तन्मसि अस्ताभ्यां नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः अङ्गुष्ठाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः तर्जनेभ्यः नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः मध्यमाभ्यां नमः तत्पुरुषा विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात् अनामिकाभ्यां नमः ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो कनिष्ठिकाभ्यां नमः नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतयेऽम्बिकापतये उमापतये पशुपतये नमो नमः करतलकरपृष्ठाभ्यां नमः नमो वक्किरिकेभ्यो देवानागुंहृदयेभ्यः हृदयाय नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमः पृष्ठाय नमः नमस्तक्षभ्यो हृदकारेभ्यश्च वो नमः कक्षाभ्यां नमः नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमः पार्श्वाभ्यां नमः विज्यं धनुक्कपर्धिनो विशल्यो बाणवागुम् उत अनेसन्नस्येषव आभुरस्य निसङ्गतिः जठराय नमः हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधारपृथिवीं ध्यामुते मां कस्मै देवाय हविषा विधेमा नाभ्यै नमः मीडुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्यं वसान आचर पिनाकं बिभ्रदागहि कट्यै नमः ये भूतानामधिपतयो विसिकाशक्कबद्धिनः तेषागुं सहस्रयोजने वदन्वानि तन्मसि गुह्याय नमः ये अन्नेषु विवेद्यन्ति पात्रेषु पिबतो जनानु तेषागुं सहस्रयोजने वदन्वानि तन्मसि अण्डाभ्यां नमः सशिराजात वेद अक्षरं परमं पदं वेदानागुं शिरवुत्तमं जात वेदसे शिरसि माता ब्रह्मभूर्भुवः सुवरोम् अपानाय नमः मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानो वधे पितरं मोतमातरं प्रियामाणस्तनुवो रुद्रैरिषः ऊर्भ्यां नमः एष ते रुद्रभागस्तञ्जुजस्वतेनावसेन परो मूजवतो ते ह्यवततधन्वा पिनाकहस्तकृत्तिवासाः जानुभ्यां नमः सगुं सृष्टसि सोपा बाहुषद्यूर्ध्वधन्वा प्रतिहिता विरस्ता बृहस्पते परिदीया रथेन रक्षोहा मित्रागुम् अपवादमानः जङ्गाभ्यां नमः विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं च यतु सर्वो ह्येषरुद्रस्तस्मै रुद्राय नमो अस्तु गुल्पाभ्यां नमः ये पदां पतिरक्षय ऐलवृधा यव्युतः तेषागुं सहस्रयोजने वदन्वानि तन्मसि पादाभ्यां नमः
अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषको अहीगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः कवचाय नमः नमो भिल्मिने च कवचने च नमः श्रुताय शुश्रुतसेनाय च उपकवचाय नमः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः नेत्रत्रयाय वौषटो प्रमुञ्चदन्वनस्त्वमुभयोरात्मयोज्यां याश्च ते हस्तैषवपराता भगवो वप अस्त्राय पटो ययेतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्तिरे तेषागुं सहस्रयोजने वदन्वानि तन्मसि इति दिग्बन्धः। ओं नमो भगवते रुद्राय नमस्कारान्यसेतु ओं मूर्ध्न्यै नमः नम नासिकायै नमः ओं ललाटाय नमः भं मुखाय नमः गं कण्ठाय नमः वं हृदयाय नमः तें दक्षिणहस्ताय नमः रुं वामहस्ताय नमः ध्राम्नाभ्यै नमः यं पादाभ्यां नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः पादाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो नोन्मनाय नमः ऊरुभ्यां नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः हृदयाय नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् मुखाय नमः ईशानः सर्वविद्यानां सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो मूर्ध्यै नमः ओम अस्य श्री हंसगायत्री स्तोत्रमहामन्त्रस्य आत्मा ऋषिः परमा आत्मा देवता अव्यक्तगायत्री छन्दः हंसगायत्री प्रसादसिद्ध्यद्दे हंसगायत्री जपे विनियोगः हंसाम् अंगुष्ठाभ्यो नमः हंसीं तज्जनेभ्यो नमः हंसो मध्यमाभ्यो नमः हंसैं अनामिकाभ्यो नमः हंसौं कनिष्ठिकाभ्यो नमः हंसः करतलकर्पृष्ठाभ्यो नमः हंसां हृदयाय नमः हंसीं शिरसे स्वाहा हंसों शिखायै वषटु हंसैं कवचाय हुं हंसौं नेत्रत्वयाय वौषटु हंसः अस्त्राय पटु ॐ भूर्भुवस्वरोमिति दिग्बन्धः गमागमस्तं गमनादिशून्यं चिद्रूपदीपं तिमिरापहारं पश्यामि ते सर्वजनान्तरस्तं नमामि हंसं परमात्मरूपं देहो देवालयप्रोक्तो जीवो देवः सनातनः त्यजेदज्ञाननिर्माल्यं सोऽहं भावेन पूजयेत् हंस हंस परमहंसः सोऽहं हंसः सोऽहं हंसः हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् हंस हंसेति यो ब्रूयादहंसो नाम सदाशिवः एवं न्यासविधिं कृत्वा ततः सम्पुटमारभेत् ओं भूर्भुवस्सुवः ओं ओं त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहवगुं सोरविन्द्रं कुवेणुचक्रं पुरोहोतमिन्द्रगुस्वस्ति नो मघवाधात्विन्द्रः ओं नमो भगवते रुद्राय ओं ओं पूर्वदिग्भागे इन्द्राय नमः ओं भूर्भुवस्सुवः ओं नं त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हीडो वयासि श्रेष्ठाः यजिष्ठो वर्णितमस्सोचुचानो विश्वाद्वेषागुंसि प्रमुग्ध्यस्मतो ओं नमो भगवते रुद्राय नम ओं आग्नेयदिग्भागे अग्नये नमः ओं भूर्भुवस्सुवः ओं ॐ सुगन्धः पन्तामभयं कृणोतु यस्मिन् नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रकुं हविषाय जामा ओं नमो भगवते रुद्राय ओं ॐ दक्षिणदिग्भागे यमाय नमः ओं भूर्भुवस्सुवः ओं भं असुन्वन्तमयजमानमिच्छस्तेन स्येत्यान्तस्करस्यान्वेषी अन्यमस्मदिच्च सातयित्या नमो देवि निरुते तुभ्यमस्तु ओं नमो भगवते रुद्राय भं ॐ निरुतदिग्भागे निरुतये नमः ओं भूर्भुवस्सुवः ओं घं
तत्त्वायामि ब्रह्मणा वन्दमानस्तदा स आस्ते यजमानो हविर्भिः अहेडमानो वरुणे हवोदृशगुं समान आयुप्रमोषीः। ओ नमो भगवते रुद्राय। गम ओं पश्चिमदिग्भागे वरुणाय नमः। ओं भूर्भुवस्सुवः। ओं वं आनो नियुद्भिस्सतिनीभिरध्वरं सहस्रनीभिरुपयाहि यज्ञं वायो अस्मिनि हविषि मातयस्व योऽयं पात स्वस्तिभिः सदा नः। ओ नमो भगवते रुद्राय। वं ओं वायवदिग्भागे वायवे नमः। ओं भूर्भुवस्सुवः। ओं ते वयगुं सोमव्रते तव मनस्तनोषु बिभ्रतः प्रजावन्तो असीमहि इन्द्राणी देवी सुभगा सुपत्नी। ओ नमो भगवते रुद्राय। तें ओं उत्तरदिग्भागे कुबेराय नमः। ओं भूर्भुवस्सुवः। ओं रुं तमीशा आनञ्जगतस्तस्तु सस्पतिं धियं जिन्वमवसे होमये वयं पोषाणो यदा वेदसामसद्धृदे रक्षिता पायुरदब्धस्वस्तये। ओ नमो भगवते रुद्राय। रुं ओं ईशानदिग्भागे ईशानाय नमः। ओं भूर्भुवस्सुवः। ओं द्राम् अस्मे रुद्रामेहना पर्वतासो वृत्रहत्ये बरहूतौ शजोषाः यः संसते स्तुवते धायि वज्र इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः। ओ नमो भगवते रुद्राय। द्राव ओं ऊर्ध्वदिग्भागे आकाशाय नमः। ओं भूर्भुवस्सुवः। ओं यं स्योना पृथिवीववारुक्षरा निवेशनीं यच्चानः सर्मसप्रदाः। ओ नमो भगवते रुद्राय। यं ओं अधोदिग्भागे पृथिव्यै नमः। ओं भूर्भुवस्सुवः। ओं ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च त्रातारविन्द्रमवितारविन्द्रगुं हवे हवे सुहवगुं सोरविन्द्रम् उवेनुचक्रं पुरुहूतमिन्द्रग्स्वस्ति नो मघवादात्विन्द्रः। नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ओ नमो भगवते रुद्राय। ओं ॐ पूर्वदिग्भागे लाडस्थाने इन्द्राय नमः। ओं भूर्भुवस्सुवः। ओं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वयाशेष्टाः यजिष्ठो वह्नितमस्सोऽशुशानो विश्वाद्वेषागुंसि प्रमुग्ध्यस्मतो। नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ओ नमो भगवते रुद्राय। नम ओं आग्नेयदिग्भागे नेत्रस्थाने अग्नये नमः। ओं भूर्भुवस्सुवः। ओं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। सुगन्धः पन्तापभयं कृणोतु यस्मिन्नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रगुं हविषाय जामां। नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ओं ॐ दक्षिणदिग्भागे कर्णस्थाने यमाय नमः। ओं भूर्भुवस्सुवः। ओं भं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। असुन्वन्तमयजमानमिच्छस्तेन स्येत्यान्तस्करस्यान्वेषी अन्यमस्मदिच्च सातयित्या नमो देवि निवृते तुभ्यमस्तु। नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ओ नमो भगवते रुद्राय। भं ॐ निरृतदिग्भागे मुखस्थाने निरृतये नमः। ओं भूर्भुवस्सुवः। ओं गं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। तत्त्वायामि ब्रह्मणा बन्धमानस्तदा स आस्ते यजमानो हविर्भिः अहेडमानो वरुणे हवोदृशगुं समान आयुप्रमोषीः। नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ओ नमो भगवते रुद्राय। गम ओं पश्चिमदिग्भागे बाहुस्थाने वरुणाय नमः। ओं भूर्भुवस्सुवः। ओं वं
नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च आनो नियद्भिस्थितनिभिरद्भरं सहस्रनेभिरुपयाहि यज्ञं वायो हस्मिन् हविषि मादयस्व योऽयं पात स्वस्तिभिस्तदा नः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय वं ॐ वायवदिग्भागे नासिकास्ताने वायवे नमः ॐ भूर्भुवस्सुवः ॐ ते नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च वयगुं सोमं व्रते तव मनस्तनोषु बिभ्रतः प्रजावन्तो अशीमहि इन्द्राणी देवी सुभगा सुपत्नी नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय तें ॐ उत्तरदिग्भागे जठरस्थाने कुबेराय नमः ॐ भूर्भुवस्सुवः ॐ रुं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च तमीश आनञ्जगतस्तस्तु सस्पतिं धियं जन्ममवसे होमये वयं पूषाणो यदा वेदसामसद्धृधे रक्षिता पायुरदब्धस्वस्तये नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय रुं ॐ ईशानदिग्भागे नाभिष्ठाने ईशानाय नमः ॐ भूर्भुवस्सुवः ॐ द्रां नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च अस्मे रुद्रा मेहना पर्वतासो उत्रहत्ये बलभूतौ सजोषाः यः संसते स्तुवते धायि वज्र इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय द्रां ॐ ऊर्ध्वदिग्भागे मूर्धस्थाने आकाशाय नमः ॐ भूर्भुवस्सुवः ॐ यं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च स्योना पृथिवीभवानृक्षरा निवेशनीं यच्चानः शर्मसप्रदाः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय यं ॐ अधोदिग्भागे पादस्थाने पृथिव्यै नमः ॐ भूर्भुवस्सुवः ॐ अं विभुरसि प्रवाहणो रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों शिखास्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ आं वह्निरसि हव्यवाहनो रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों शिरसिस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ इं स्वात्रोऽसि प्रचेता रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय इं ॐ भूर्भुवस्सुवरो मूर्ध्निस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ईं तुदोषि विश्ववेदा रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ईं ॐ भूर्भुवस्सुवरो ललाटस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ उसिगसि कवि रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरो नेत्रस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ अङ्गारिरसि बम्बारि रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरो कर्णस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ रुं अवस्युरसि दुवस्वा रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय रुं ॐ भूर्भुवस्सुवरो मुखस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ रूं चन्द्यूरसि माज्जालीयो रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि मामाहि गुंसीः ॐ नमो भगवते रुद्राय रुं ॐ भूर्भुवस्सुवरो कण्ठस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ रुं
सम्राडकृशाणु रौद्रेणानीकेन पाहि मा आग्ने पिपुर्हि माहि गुंसीः ओं नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों बाहुस्थाने रुद्राय नमः ओं भूर्भुवस्सुवः ओं नृं परिषद्योऽसि पवमानो रौद्रेणानीकेन पाहि मा आग्ने पिपुर्हि माहि गुंसीः ओं नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों हृदयस्थाने रुद्राय नमः ओं भूर्भुवस्सुवः ओं यें प्रतक्वासि नवस्वा रौद्रेणानीकेन पाहि मा आग्ने पिपुर्हि माहि गुंसीः ओं नमो भगवते रुद्राय ऐं ओं भूर्भुवस्सुवरों नाभिस्थाने रुद्राय नमः ओं भूर्भुवस्सुवः ओं ऐं असमृष्टोऽसि हव्यसूदो रौद्रेणानीकेन पाहि मा आग्ने पिपुर्हि माहि गुंसीः ओं नमो भगवते रुद्राय ऐं ओं भूर्भुवस्सुवरों कटिस्थाने रुद्राय नमः ओं भूर्भुवस्सुवः ओं ऋतधामासि सुवर्ज्योति रौद्रेणानीकेन पाहि मा आग्ने पिपुर्हि माहि गुंसीः ओं नमो भगवते रुद्राय ओं भूर्भुवस्सुवरों ऊरुस्थाने रुद्राय नमः ओं भूर्भुवस्सुवः ओं ब्रह्मज्योतिरसुबद्धामा रौद्रेणानीकेन पाहि मा आग्ने पिपुर्हि माहि गुंसीः ओं नमो भगवते रुद्राय ओं भूर्भुवस्सुवरों जानुस्थाने रुद्राय नमः ओं भूर्भुवस्सुवः ओं अजो ओस्येकपात्रौद्रेणानीकेन पाहि मा आग्ने पिपुर्हि माहि गुंसीः ओं नमो भगवते रुद्राय ओं भूर्भुवस्सुवरों जङ्गास्थाने रुद्राय नमः ओं भूर्भुवस्सुवः ओं अहिरसि बुध्नयो रौद्रेणानीकेन पाहि मा आग्ने पिपुर्हि माहि गुंसीः ओं नमो भगवते रुद्राय ओं भूर्भुवस्सुवरों पादस्थाने रुद्राय नमः त्वगस्तिगतैः सर्वपापैः प्रमुच्यते सर्वभूतेष्वपराजितो भवति ततो भूतप्रेतपिशाचबद्धब्रह्मराक्षसयक्षयमदूतशाकिनी डाकिनी अग्निसर्पस्वापदं शत्रुतस्करज्वराद्युपद्रवजोपघाताः सर्वे ज्वलन्तं पश्यन्तु मां रक्षन्तु यजमानं रक्षन्तु सहकुटुम्बानां रक्षन्तु सर्वान् महाजनान् रक्षन्तु ओं मनो ज्योतिर्जषदामाज्यं विच्छिन्नै यज्ञगुं समिमं ददातु या यष्टावशसो निमुचश्च ताः सन्ददामि हविषावृतेन गुह्याय नमः अवो ओद्यग्निः समिधा जनानां प्रतिधेनमिवायति मुषासं यह्वा इव प्रवयामुज्जिहाना प्रभानवस्य स्रतेनाकमच्चा नाभ्यै नमः अग्निर्मूर्धा दिवः ककुत्पतिपृथिव्या अयम् अपागुं रेतागुं सजिन्वतीं हृदयाय नमः मूर्धानन्दिवो अरतिं पृथिव्या वै ईश्वानरमृताय जातमग्निं कविगुं सम्राजमदितिं जनानामासन्नापात्रं जनयन्त देवाः कण्ठाय नमः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजावृतेनाभिवस्ताम् उरोर्वरीयो वरिवस्ते अस्तु जयन्तं त्वामनुमदन्तु देवाः मुखाय नमः जातवेदा यदि वा पावकोऽसि वैश्वानरो यदि वा वैदितोऽसि सम्प्रजाभ्यो यजमानाय लोकम् ऊर्जं पुष्टिं दददभ्याववृस्व शिरसे नमः ब्रह्मा आत्मन् वदसृजतां तदकामयतां समात्मना पद्येति आत्मन्नात्मन्यित्यामन्त्रयतां तस्मै दशमघुं हूतप्रत्यशृणोतु सदशहूतो भवतु दशहूतो हवै नामैषः तं वा एतं दशहूतगुं सन्तं दशहूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्यित्यामन्त्रयतां तस्मै सप्तमगुं हूतप्रत्यशृणोतु स सप्तहूतो भवतु सप्तहूतो हवै नामैषः तं वा एतगुं सप्तहूतगुं सन्तं सप्तहूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्यित्यामन्त्रयताम् तस्मै षष्ठगुं हूतप्रत्यशृणोतु स षड्ढूतो भवतु षड्ढूतो हवै नामैषः तं वा एतगुं षड्ढूतगुं सन्तं
षड्डोतेत्याचक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्यित्यामन्त्रयतां तस्मै पञ्चमगुं हूतप्रत्यशृणोतु स पञ्चहूतो भवतु पञ्चहूतो हवै नामैषः तं वा एतं पञ्चहूतगुं सन्तं पञ्चहूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्यित्यामन्त्रयतां तस्मै चतुर्दगुं हूतप्रत्यशृणोतु स चतुर्हूतो भवतु चतुर्हूतो हवै नामैषः तं वा एतं चतुर्हूतगुं सन्तं चतुर्हूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः तमब्रवीत् त्वं वै मे नेदिष्टगुं हूतप्रत्यस्रौषीः त्वयैनानाख्यातार इति तस्मान्नु हैनागुश्चतुर्हूतार इत्याशिक्षते तस्मा शुश्रूषपुत्रा नागुं हृदयतमः नेदिष्टो हृदयतमः नेदिष्टो ब्रह्मणो भवति य एवं वेद आत्मने नमः येनेदं भूतं भुवनं भविष्यत् परिगृहीतमृतेन सर्वं येन यज्ञस्त्रायते सप्तहोता तन्मे मनस्सिव सङ्कल्पमस्तु येन कर्माणि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ति यः संयतमनुसयन्ति प्राणस्तन्मे मनस्सिव सङ्कल्पमस्तु येन कर्मा आन्यपशो मनीषिणो यज्ञे कृण्वन्ति विदधेषु धीराः यदपूर्वै यक्षमन्तप्रजानां तन्मे मनस्सिव सङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो दजश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरुते किञ्चन कर्म क्रियते तन्मे मनस्सिव सङ्कल्पमस्तु शुषारदिरस्वानि वयन्मनुष्या आन्ये नीयते भीसुभिर्वाजिन इव रुत्प्रतिष्ठं यदजिरञ्जिविष्टं तन्मे मनस्सिव सङ्कल्पमस्तु यस्मिन् रुचः सामयजोगुंसु यस्मिन् प्रतिष्ठारदनाभाविवाराः यस्मिग्गश्चित्तगुं सर्वमूतं प्रजानां तन्मे मनस्सिव सङ्कल्पमस्तु यदत्र षष्ठं तिसदगुं सुवीरै यज्ञस्य गुह्यन्नवनाभमाय्यं न च पञ्चत्रिगुंशतै यत्परञ्च तन्मे मनस्सिव सङ्कल्पमस्तु यज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तदैवैति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनस्सिव सङ्कल्पमस्तु येनेदं विश्वं जगतो बभूव ये देवापि महतो जातवेदाः तदेवाग्निस्तमसो ज्योतिरेकं तन्मे मनस्सिव सङ्कल्पमस्तु येन द्यौ पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च येनेदं जगद्व्याप्तं प्रजानां तन्मे मनस्सिव सङ्कल्पमस्तु ये मनोहृदये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषि सञ्चरन्तं तन्मे मनस्सिव सङ्कल्पमस्तु अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यत् सूक्ष्मा सूक्ष्मतरं ज्ञेयं तन्मे मनस्सिव सङ्कल्पमस्तु एका च दशशतं च सहस्रं चायुतं च नियुतं च प्रयुतं चाद्भुतं च न्यद्भुतं च तन्मे मनस्सिव सङ्कल्पमस्तु ये पञ्चादशशतगुं सहस्रमयुतं यद्भुतं च ते अग्निचित्तेष्टकास्तगुं शरीरं तन्मे मनस्सिव सङ्कल्पमस्तु वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनस्सिव सङ्कल्पमस्तु यस्त्यैतं धीरा आपुनन्ति कवयो ब्रह्माणमेतं त्वा वृणुतुमिन्दुं स्थावरं जङ्गमं द्यौराकाशं तन्मे मनस्सिव सङ्कल्पमस्तु परात् परतरं चैव यत्पराश्चैव यत्परं यत्परात् परतो ज्ञेयं तन्मे मनस्सिव सङ्कल्पमस्तु परात् परतरो ब्रह्मा तत्परात् परतो हरिः तत्परात् परतो दीचस्तन्मे मनस्सिव सङ्कल्पमस्तु या वेदादिषु गायत्री सर्वव्यापी महेश्वरी ऋग्यजुस्सामादर्वैश्च तन्मे मनस्सिव सङ्कल्पमस्तु यो वै देवं महादेवं प्रयतः प्रणवः शुचिः यः सर्वे सर्ववेदैश्च तन्मे मनस्सिव सङ्कल्पमस्तु प्रयतः प्रणवोङ्कारं प्रणवं पुरुषोत्तमम् ओङ्कारं प्रणवात्मानं तन्मे मनस्सिव सङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते एह्यज ईश्वरः अकायो निर्गुणो ह्यात्मा तन्मे मनस्सिव सङ्कल्पमस्तु गोविर्जुष्टं धनेन ह्यायुषा च बलेन च
प्रजया पशुभिः पुष्कराक्षं तन्मे मनः शिवसङ्कल्पमस्तु त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतात् तन्मे मनः शिवसङ्कल्पमस्तु कैलासशिखरे रम्ये शङ्करस्य शिवालये देवतास्तत्र मोदन्ते तन्मे मनः शिवसङ्कल्पमस्तु कैलासशिखरावासं हिमवद्गिरिकन्यकां नीलकण्ठं त्रिनेत्रं च तन्मे मनः शिवसङ्कल्पमस्तु विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्तवितवस्पतस्पातो विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्तवुत विश्वतस्पातो सम्बाहुभ्यान्नमति सम्पतत्रैर्द्या वा पृथिवी जनयन् देव एकस्तन्मे मनः शिवसङ्कल्पमस्तु चतुरो वेदानधीयीत सर्वशास्त्रमयं विदुः इतिहासपुराणान् तन्मे मनः शिवसङ्कल्पमस्तु मानस्तोकेतनये मान आयुषिमानो गोषुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो बधिर्हविष्मन्तो नमसा विधेमते तन्मे मनः शिवसङ्कल्पमस्तु मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितम् मानो वधे पितरं मोतमातरं प्रिया मानस्तनुवो रुद्रेशस्तन्मे मनः शिवसङ्कल्पमस्तु ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमस्तन्मे मनः शिवसङ्कल्पमस्तु कद्रुद्राय प्रचेतसे मीडुष्टमाह्यतव्यसे ओचेम शन्तमगुं हृदे सर्वो ह्यश्रुद्धस्तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु ब्रह्मयज्ञानं प्रथमं पुरस्ताद् विसीमतः सुरुचो वेन आवह स बुद्ध्या उपमा अस्य विष्ठा सतश्च योनिमशतश्च विवस्तन्मे मनः शिवसङ्कल्पमस्तु यः प्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु या आत्मदा बलदा यस्य विश्व उपासते पशुतै यस्य देवाः यस्य छायामृतै यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सुय भोषधीषु यो रुद्रो विश्वो भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु गन्धद्वारान्तरादर्शा नित्यपुष्टाङ्करीषिणीं ईश्वरीघुं सर्वभूतानां तापयो बह्वये श्रियं तन्मे मनः शिवसङ्कल्पमस्तु नमकञ्चमकञ्चैव पुरुषोक्तं च यद्विदुः महादेवं च तत्तुल्यं तन्मे मनः शिवसङ्कल्पमस्तु यैदगुं शिवसङ्कल्पगुं सदा ध्यायन्ति ब्राह्मणाः ते परं मोक्षं गमिष्यन्ति तन्मे मनः शिवसङ्कल्पमस्तु ओ नमो भगवते रुद्राय शिवसङ्कल्पगुं हृदयाय नमः ओम सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपादं स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष ये वेदगुं सर्वं यद्भूतै यच्च भव्यम् उतामृतत्वस्येषाणः यतन्नेनातिरोहति एतावानस्य महिमाम् अतो जायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वपदैत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वङ्घ्यक्रामतो शासनानशने अभीं तस्माद्विराडजायतां विराजो अधिपूरुषः स जातो अत्यरिष्यतां पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वतां वसन्तो अस्यासीदाज्युं ग्रीष्मयुध्मः शरद्धविः सप्तास्यासन् परिदयः त्रिसप्तसमिधः कृताः देवायज्ञं तन्वाणाः अपध्नन् पुरुषं पशुं तैयज्ञं वरेषि प्रोक्षन्नो पुरुषं जातमग्रतः तेन देवा अयजन्तां साध्या ऋषयश्च ये तस्मादिज्ञाः सर्वहुतः संवृतं षदाज्यं पशुगुस्तागुश्चक्रे वायुव्यानो आरण्यान् ग्राम्याश्च ये तस्मादिज्ञाः सर्वहुतः ऋषः सामानि जज्ञिरे छन्दागुं च जज्ञिरे तस्मात् यजुस्तस्मादजायतां तस्मादस्वा अजायन्ताम् एके शोभया ततः गावोह जज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं व्यददुः कथिताभ्यकल्पयन् मुखं किमस्य कौ बाहु कावूरूपादा उच्येते
ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरू तदस्य द्वैस्यः पद्व्यागुं शूद्रो अजाह्यतां चन्द्रमा मनसो जातः चक्षुः सूर्यो अजाह्यतां मुखादिन्दश्चाग्निश्च प्राणाद्वायुरजायतां नाभ्या आसीदन्तरिक्षं शीर्ष्णोऽध्यौ समवर्तताम् पद्भ्यां भूमद्दिसस्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदा जहाराम् चक्रप्रविद्वान् पदिचस्ततस्रः तमेवं विद्वानमृतः भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेह नाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः ॐ नमो भगवते रुद्राय पुरुषोक्तगुं शिरसे स्वाहा ॐ अद्य सम्भूत पृथिव्यैरसाच्च विश्वकर्मणः संवर्तताधिं तस्य त्वस्था विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतः भवति नान्यः पन्था विदिते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः तपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रतब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनव्यात्तम् इष्टं मनिषाणाम् अमुं मनिषाणां सर्वं मनिषाणाम् ॐ नमो भगवते रुद्राय उत्तरनारायणगुंसिकायै वषटो ॐ आशुस्यशानो वृषभो न युग्मो घनः क्षोभनर्षर्षणीनां संक्रन्दनो निमिष एकवीरस्य तगुंसेन अजयः साकमिन्द्रः संक्रन्दनेन निमिषेण जिष्णुना युत्कारेण दुश्चवनेन दृष्णुना तदिन्द्रेण जयत सत्सहद्वैयुधो नरहिषुहस्तेन वृष्णां सहिषुहस्तैः सनिसङ्गिभिर्वसे सग्गुष्टा सयुध इन्द्रो घनेन सगुं सृष्टसि सोमपा बाहुषद्यूर्ध्वधन्वा प्रतिहिताभिरस्तां बृहस्पते परिधीया रदेन रक्षोहामित्रागुम् अपबाधमानः प्रभञ्जन्सेन प्रमृणो युधा जयन्नस्माकमेध्यवितारधानां गोत्रविदं गोविदं वज्रबाहुं जयन्तमज्ञप्रमुणन्तमोजसा यमगुं स जाता अनुवीरयद्वमिन्द्रगुं सखायोऽनुसगुं रबद्धं बलविज्ञायस्तविरप्रहीवस्प्रवीरः सहस्वान् वाजी सहमानवुग्रः अभिवीरो अभिसत्त्वा सहोजा जैत्रमिन्द्रतमातिष्ठगोवितु अभिगोत्राणि सहसा गाहमानो दायो वीरस्य तमन्युरिन्द्रः दुश्चवनपृतनाशालयुध्योऽस्माकगुंसेना अवतु प्रयुस्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतु सोमः देवसेनानामविभञ्जतीनां जयन्तीनां मरुतो यन्त्वग्रे इन्द्रस्य वृष्णो वरुणस्य राज्ञादित्यानां मरुतागुंस्यद्दवुग्रं महामनसा भुवनच्चवानां घोषो देवानां जयता मुदस्थात् अस्माकमिन्दः समृतेषु ध्वजेष्वस्माकय्या इषवस्था जयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मानु देवा अवताहवेषु उद्दर्शय मघवन्नायुधानि सत्तनामामकानां महागुंसि उद्धृत्रहन् वाजिनान् जयतामेतु घोषः उपप्रेत जयता नरस्थिरा वस्सन्तु बाहवः इन्द्रो वस्यर्म यच्चत्वना दृश्या यदा सदा
परापतम् अवसृष्टा परापत सर्व्ये ब्रह्म सगुंसितां गच्छामित्रान् प्रविश महिषान् कञ्चनोच्चिषः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजामृतेनाभिवस्ताम् उरोर्वरीयो वरिवस्ते अस्तु जयन्तन्त्वा मनुमदन्तु देवाः यत्र बाणा सम्पतन्ति कुमारा विशिखा इव इन्द्रो नस्तत्र वृत्रः विश्वः शर्म यच्छतु ओ नमो भगवते रुद्राय आशुषाणो अप्रतिरधं कवचायहुम् ॐ प्रतिपूरुषमेककपाला निर्वपत्येकपतिरिक्तै यावन्तो गृह्या आस्मस्तेभ्यः कमकरं पशूनागुं शर्माचि शर्म यजमानस शर्म मे यच्चैक एव रुद्रो न द्वितीयायतस्ताम् आकुस्ते रुद्रपशुस्तञ्जुषत्वेषते रुद्रभागः सहस्रस्राम्बिकया तञ्जुजस्वभेषजङ्गभेश्वाय पुरुषाय भेषजमदो अस्मभ्यं भेषजगुं सुभेषजै यदा सते सुगं मेषाय मेष्या अव आम्बरुद्रमदिमह्यवदेवन्तयम्भकं यदा न श्रेयसक्करद्यदानो वशसक्करद्यदान पशुमतक्करद्यदानो व्यवसाय यातु त्र्यम्बकैजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतातु एष ते रुद्रभागस्तञ्जुजस्वतेनावसेन परो मूजवतो ते ह्यवतत धन्वापिनाकहस्तकृत्तिवासाः प्रतिपूरुषमेककपाला निर्वपति जाता एव प्रजा रुद्रा निर्वदयते एकमतिरिक्तं जनिष्यमाना एव प्रजा रुद्रा निर्वदयते एककपाला भवन्ति एकधैव रुद्रं निर्वदयते नाभिघारयति यदभिघारयेतु अन्तरवचारुणगुं रुद्रं कुर्यात् एकोल्मुखेन यन्ति तद्विरुद्धस्य भागधेयम् इमान् दिशयन्ते एषा वै रुद्रस्य दिकुं स्वायामेव दिशि रुद्रं निर्वदयते रुद्रो वा अपसुकाय आहुत्यै नातिष्ठताम् असौ ते पशुरुतिर्दिशेध्यं द्विष्यात् यमेव द्वेष्ठीं तमस्मै पशुर्निर्दिशति यदि न द्विष्यात् आकुस्ते पशुरुतिब्रूयात् न ग्राम्यान् पशून् हिनस्ति नारण्यानो चतुष्पदे जुहूति एष वा अग्निना षड्भिषो नाम अग्निवत्येव जुहूति मध्यमेन पर्णेन जुहूति सृग्वेषाम् अधो खलु अन्तमेनैव होतव्यम् अन्तत एव रुद्रं निर्वधयते एष ते रुद्रभागः सहस्रस्राम्भिकयेत्याह शरद्वा अस्याम्भिका स्वसां तया वा एष हिनस्तिं यगुं हिनस्तिं तयैवैनगुं सह शमयतिं भेषजङ्घव इत्याह यावन्त एव ग्राम्याः पशवः तेभ्यो भेषजङ्घरोतिम् अवाम्बरुद्रमदिमहीत्याह आशिषमेवैतामाशा आस्ते त्रयम्बकैयजामह इत्याह मृत्योर्मुक्षीयमामृतादिति वा वै तदाह उत्किरन्तीं भगस्य लीप्सन्ते मूते कृत्वा सजन्ति यदा जनय्यते वसङ्करोति तादृगे वततु एष ते रुद्रभाग इत्याह निरवत्यै अप्रतीक्षमायन्ति अपः परिषिञ्चति रुद्रस्यान्तरहित्यै प्रवायेते एस्माल्लोकाच्यवन्ते ये त्र्यम्बकैश्चरन्ति आदित्यं चरुं पुनरेत्य निर्वपति यं वा अदितिः अस्यामेव प्रतितिष्ठन्ति ओ नमो भगवते रुद्राय प्रतिपूरुषं बिभ्राडिति नेत्रत्रयाय वौषट् ॐ त्वमग्ने रुद्रो असुरो महो दिवस्त्वगुं सिद्धो मारुतं पृक्ष ईशिषे त्वं वातैररुणैर्याशिशङ्गयस्त्वं पूषा विदतपाशिनुत्मनाम् आवो राजानमद्वरस्य रुद्रगुं होतारगुं सत्ययजगुं रोदस्योः अग्निं पुरातनयित्नो रचित्ताद्धिरन्यरूपमवसे कृणुध्वम् अग्निर्होतानि ससादाय जीयानुपस्ते मातुः सुरभावुलोके युवा कविपुरनिष्ठरुता वा दत्ता कृष्णीनामुतमद्य युद्धः साध्वीमकद्देववीतिन्नो अद्य यज्ञस्य जिह्वामविदामगुह्यां स आयुराघा आसुरभिर्वसानो भद्रामकद्देवहूतिन्नो अध्याम्
अक्रन्ददग्निस्तनयन्निवद्योः क्षामारेरिहद्विरुदः समञ्जन्नं सद्यो जज्ञानो विहीमिद्दो अख्यदा रोदसी भानुना भात्यन्तः त्वे वसूनि पूर्वणीकहोतर्दोषावस्तोरेरिरे यज्ञियासः क्षामेव विश्वा भुवनानि यस्मिन् सगुं सौभगानि ददिरे पावके तुभ्यन्ता अङ्गिरस्तं विश्वा सुक्षितय पृथको अग्ने कामाय ये मिरे अस्यामतङ्कामग्ने तवोत्यस्यामरयुगुं रयुवः सुवीरम् अस्याम वाजमविवाजयन्त्योऽस्यामद्युम्नमजराहिरन्ते श्रेष्ठय्यविष्ठभारताग्ने द्युमन्तमाभराम् वसो पुरुस्पृहगुं रयिं सस्वितानस्तन्यतो रोचनस्ता अजरेभिर्नानदद्भिर्यविष्टः यप्पावकः पुरुतमः पुरोनि पृदोनि यग्निरनुयाति भर्वन्नम् आयुस्ते विश्वतो धददयमग्निर्वरेण्यः पुनस्ते प्राण आयति परायक्ष्मगुं सुवामिते आयुर्दा अग्ने हविषोषुषाणो घृतप्रतीको घृतयो निरेधिं घृतं पीत्वा मधुचारुगव्यं पितेव पुत्रमभिरक्षिताधिमं तस्मै ते प्रतिहर्यते जातवेदो विचर्षणे अग्ने जनामि सुष्ठितिं दिवस्परिप्रथमं जज्ञे अग्नस्मद्वितीयं परिजातवेदाः तृतीयमप्सुनृमणा अजस्रमिन्दान येनञ्जरते स्वादीः सुचिप्पावकवन्द्योऽग्ने बृहद्विरोचसे त्वङ्घृतेभिराहुतः दृशानो रुक्मवर्यावद्यौ दुर्दर्शमायुश्रिये रुचानः अग्निरमृतो अपवद्वयोभिर्द्यनेम् अग्निरमृतो अपवद्वयोभिर्यदेनन्द्यौरजनयः सुरेताः आयदिशे नृपतिं तेज आनुःसुशिरेतो निशक्त्यन्द्यौरभीके अग्निस्सर्दमणवद्ययुवानग्स्वादयन् जनयः स तेजीयसा मनसा त्वोत उत शिक्षस्वपत्यस्य शिक्षोः अग्ने रायोर्तमस्य प्रभूतौ भूयामते सुष्टुतयश्च वस्वः अग्ने सहन्तमामरद्युम्नस्य प्रासहारयिं विश्वायच्चर्षणीरभ्यासा वाजेषु सा सहतु तमग्ने पृतना सहगुं रयुगुं सहस्व आभरां त्वगुं हि सत्यो अद्भुतो दाता वाजस्य गोमतः उक्षान्नाय वशान्नाय सोमपृष्ठाय वेदसे सोमैर्विधेयमाघ्नये वद्माहि सूनु अस्यद्मसद्वा चक्रे अग्निर्जनुषाज्यमान्नं सत्वन्नवोर्जसनवोर्जन् धाराजेवजेर्वृषेक्षे स्यन्तः अग्न आयोगुंसि पवस आसुवोर्जमि सञ्चनः आरे भादस्वदुच्छुना अग्ने पवस्वस्वप अस्मे वच्चस्सु वीर्यं ददत्पोषगुं रयिं मयीम् अग्ने पावकरोषिषा मन्द्रया देवजिह्वया आदेवान् वक्षियक्षिषां सनपावकदीदिवोऽग्ने देवागुं इहावः उपयज्ञगुं हविश्चनः अग्निः शुचिव्रतमः सुशिर्विप्रः सुशिक्कविः शुचिरोचत आहुतः उदग्ने शुचयस्तव शुक्रा भ्राजन्त ईरते तव ज्योतिगुष्यच्चयः ॐ त्वमग्ने रुद्रो असुरो महो दिवः त्वगुं सिद्धो मारुतं पृक्षयीशिषे त्वं वातैररुणैर्यासि सङ्गयः त्वं पूषा विदतः पाशिनुत्मना देवा देवेषु श्रयध्वं प्रथमा द्वितीयेषु श्रयध्वं द्वितीया तृतीयेषु श्रयध्वं तृतीया चतुर्देषु श्रयध्वं चतुर्था पञ्चमेषु श्रयध्वं पञ्चमा षष्ठेषु श्रयध्वं षष्ठा सप्तमेषु श्रयध्वं सप्तमा अष्टमेषु श्रयध्वं अष्टमा नवमेषु श्रयध्वं नवमा दशमेषु श्रयध्वं दशमा एकादशेषु श्रयध्वं एकादशा द्वादशेषु श्रयध्वं द्वादशा त्रयोदशेषु श्रयध्वं त्रयोदशा चतुर्दशेषु श्रयध्वं चतुर्दशा पञ्चदशेषु श्रयध्वं पञ्चदशा षोडशेषु श्रयध्वं षोडशा सप्तदशेषु श्रयध्वं सप्तदशा अष्टादशेषु श्रयध्वं अष्टादशा एकान्नविगुंसेषु श्रयध्वं एकान्नविगुंसा विगुंसेषु श्रयध्वं विगुंसा एकविगुंसेषु श्रयध्वं एकविगुंसा द्वाविगुंसेषु श्रयध्वं द्वाविगुंसा त्रयोविगुंसेषु श्रयध्वं
त्रयोविगुंसाश्चतुर्विगुंसेषसेद्धं चतुर्विगुंसा पञ्चविगुंसेषसेद्धं पञ्चविगुंसा षड्विगुंसेषसेद्धं षड्विगुंसा सप्तविगुंसेषसेद्धं सप्तविगुंसा अष्टाविगुंसेषसेद्धं अष्टाविगुंसा एकान्नत्रिगुंसेषसेद्धं एकान्नत्रिगुंसास्त्रिगुंसेषसेद्धं त्रिगुंसा एकत्रिगुंसेषसेद्धं एकत्रिगुंसा द्वात्रिगुंसेषसेद्धं द्वात्रिगुंसास्त्रयस्त्रिगुंसेषसेद्धं देवा आस्त्रिरेकादशास्त्रिस्त्रयस्त्रिगुंसाः उत्तरे भवताम् उत्तरवर्त्मानवुत्तरसत्त्वानः यत्काम इदं जुहूमि तन्मे समृध्यताम् ओ यज्ञस्यामपतयोरयीणाम् ॐ भूर्भुवस्वः स्वाहा ओ नमो भगवते रुद्राय त्वमग्ने शतरुद्रेयम् इति अस्त्राय पटो ॐ भूर्भुवः सुवरोमिति दिग्बन्धः ॐ हगुंसः सुषुषद्वसुरन्तरिक्षसद्दोता वेदिशदतिधुर्धुरो न सतो नुषद्वरसदुतसब्जोमसदब्जा गोजारुतजा अद्रिजारुतं बृहतो प्रदद्विष्णुस्तवते वीर्याय मृगो न भीमकुचरो गिरिष्ठाः यस्योरुषस्त्रिषु विक्रमणेषु अधिक्षयन्ति भुवनानि विश्वा त्र्यम्बकय्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतातु तस्सवितुर्वृणीमहे वयं देवस्य भोजनं श्रेष्ठगुं सर्वधातमं तुरम्भगस्य धीमहि विष्णुर्योनिं कल्पयतु त्वष्टारूपाणि पिगुंसतु आशिञ्चतु प्रजापतिः धाता गर्भं ददातु ते ॐ हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधारपृथिवीं ध्यामुते मां कस्मै देवाय हविषा विधेमाम् उरसा नमः ॐ यः प्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेमाम् शिरसा नमः ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरसो वेन आवह सबुद्ध्या उपमा अस्य विष्ठाः सतश्च योनिमशतश्च विवह दृष्ट्या नमः ॐ महिध्यौ पृथिवी च न इमै यज्ञं मिमिक्षतां पुपृतान्नो भरीमभिः मनसा नमः ॐ उपस्वासय पृथिवीमुदध्यां पुरुत्रा ते मनुतां विष्टितं जगतो सदुन्दुभे सजोरिन्द्रेण देवैर्धूराद्दवीयो अपसेदशत्रूणो वचसा नमः ॐ अग्ने नयसुपदाराये अस्मान् विश्वानि देववयुनानि विद्वान् योऽद्यस्मज्जुहुराणमेनो भूयिष्ठान्ते नम भुक्तिं विधेमां पद्भ्या नमः ॐ याते अग्ने रुद्रयातनोस्तया नः पाहि तस्या आस्ते स्वाहा याते अग्ने यासया रजासया हरासया तनोर्वरसिष्ठा गह्वरेष्टोग्रं वचो अपावधीं त्वेषं वचो अपावधीघुं स्वाहा कराभ्या नमः ॐ इमै यमप्रस्तरमाहि सेदाङ्घिरोभिः पितृभिः संविधानः आत्वा मन्त्रा आकविशस्तावहं त्वेनाराजन् हविषा मादयस्व कर्णाभ्या नमः उरसा शिरसा दृष्ट्या मनसा वचसा तथा पद्भ्यां कराभ्यां कर्णाभ्यां प्रणामोऽष्टाङ्ग उच्यते ॐ शान्तिः शान्तिः शान्तिः।